राधे राधे मित्रों, आइए आज हम लोग करेंगे ग्रह स्तुति, क्योंकि ग्रहों का हमारे जीवन में बहुत ही बड़ा महत्व है और जो भी हमारे जीवन में शुभ और अशुभ घटित होता है वह सब ग्रहों के प्रभाव से ही होता है। हम कोई ऊंचे पद प्रतिष्ठा को प्राप्त करते हैं वह भी ग्रहों के प्रभाव से ही प्राप्त करते हैं, और हम किसी घोर कष्ट को पाते हैं या हमारे ऊपर कोई कष्ट विपत्ति आती है तो वो भी ग्रहों के प्रभाव से ही होता है। इसीलिए हमें नित्य ही सभी ग्रहों की प्रसन्नता के लिए ग्रहों की स्तुति करनी चाहिए। तो आइए हम लोग आज श्रवण करते हैं ग्रह स्तुति। इसे हमें नित्य ही श्रवण करना चाहिए अथवा इसका पाठ करना चाहिए। ओम श्री गणेशाय नमः। सर्वेभ्यो ग्रहेभ्यो नमः। अथ ग्रह स्तुति। ॐ आदिदेव नमस्तुभ्यं सप्त सप्ते दिवाकरः। आयुरारोग्य मे देहि कुरु शान्ति शुभप्रदम्। रोहिणी सुधामूर्ते सुधारूप सुधासन। सोम सौम्यो भवास्माकं सर्वारिष्टं निवारय। कुज कुप्रभावोऽपि त्वं मङ्गलः परिध्यसे। अमङ्गलं निहत्यासु सर्वदा यक्षमङ्गलम्। बुधत्वं बुद्धिजननो बोधिवान् सर्वदा नृणां। त्वां बबोधं कुरु मे सोमपुत्र नमोऽस्तु ते। वेदशास्त्रार्थतत्त्वज्ञ ज्ञानविज्ञानपारग। विबुधार्तिहरो नित्यं देवाचार्य नमोऽस्तु ते। भार्गवो भर्गजनन शुचिश्रुतिविशारद। हृत्वा ग्रहकृतान् दोषा नारोग्य देहि मे सदा। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं। छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। महाशिरया महावक्रो दीर्घदृष्टो महाबलः। मुण्डकायोर्धकेशी च पीडां हरतु मे तमः। अधस्तार्धाङ्गभोकेतु पत्रधूमसमप्रभ। रौद्ररूप नमस्तुभ्यं मम पीडा निराकुरु। ॐ आदिदेव नमस्तुभ्यं सप्त सप्ते दिवाकरः। आयुरारोग्य मे देहि कुरु शान्ति शुभप्रदम्। रोहिणी सुधामूर्ते सुधारूप सुधासन। सोम सौम्यो भवास्माकं सर्वारिष्टं निवारय। कुज कुप्रभावोऽपि त्वं मङ्गलः परिध्यसे। अमङ्गलं निहत्यासु सर्वदा यक्षमङ्गलम्। बुधत्वं बुद्धिजननो बोधिवान् सर्वदा नृणां। त्वां बबोधं कुरु मे सोमपुत्र नमोऽस्तु ते। वेदशास्त्रार्थतत्त्वज्ञ ज्ञानविज्ञानपारग। विबुधार्तिहरो नित्यं देवाचार्य नमोऽस्तु ते। भार्गवो भर्गजनन शुचिश्रुतिविशारद। हृत्वा ग्रहकृतान् दोषा। नारोग्य देहि मे सदा। ॐ नीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। महाशिरया महावक्रो दीर्घदृष्टो महाबलः मुण्डकायोर्धकेशी च पीडां हरतु मे तमः। अधस्तार्धाङ्गभूकेतु पत्रधूमसमप्रभ रौद्ररूप नमस्तुभ्यं मम पीडा निराकुरु। ॐ आदिदेव नमस्तुभ्यं सप्त सप्ते दिवाकरः आयुरारोग्य मे देहि कुरु शान्ति शुभप्रदम्। रोहिणी सुधामूर्ते सुधारूप सुधासन सोम सौम्यो भवास्माकं सर्वारिष्टं निवारय। कुजकुप्रभावोऽपि त्वं मङ्गलः परिध्यसे अमङ्गलं निहत्यासु सर्वदा यक्षमङ्गलम्। बुधत्वं बुद्धिजननो बोधिवान् सर्वदा नृणां त्वां बबोधं कुरु मे सोमपुत्र नमोऽस्तु ते। वेदशास्त्रार्थतत्त्वज्ञ ज्ञानविज्ञानपारग विबुधार्तिहरो नित्यं देवाचार्य नमोऽस्तु ते। भार्गवो भर्गजनन शुचिश्रुतिविशारद हृत्वा ग्रहकृतान् दोषा नारोग्य देहि मे सदा। ॐ नीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। महाशिरया महावक्रो दीर्घदृष्टो महाबलः मुण्डकायोर्धकेशी च पीडां हरतु मे तमः। अधस्तार्धाङ्गभूकेतु पत्रधूमसमप्रभ रौद्ररूप नमस्तुभ्यं मम पीडा निराकुरु। ॐ आदिदेव नमस्तुभ्यं सप्त सप्ते दिवाकरः आयुरारोग्य मे देहि कुरु शान्ति शुभप्रदम्। रोहिणी सुधामूर्ते सुधारूप सुधासन सोम सौम्यो भवास्माकं सर्वारिष्टं निवारय। कुजकुप्रभावोऽपि त्वं मङ्गलः परिध्यसे अमङ्गलं निहत्यासु सर्वदा यक्षमङ्गलम्। बुधत्वं बुद्धिजननो बोधिवान् सर्वदा नृणां त्वां बबोधं कुरु मे सोमपुत्र नमोऽस्तु ते। वेदशास्त्रार्थतत्त्वज्ञ ज्ञानविज्ञानपारग विबुधार्तिहरो नित्यं देवाचार्य नमोऽस्तु ते। भार्गवो भर्गजनन शुचिश्रुतिविशारद हृत्वा ग्रहकृतान् दोषा नारोग्य देहि मे सदा। ॐ नीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। महाशिरया महावक्रो दीर्घदृष्टो महाबलः मुण्डकायोर्धकेशी च। पीडां हरतु मे तमः। अधः स्तार्धाङ्गभूकेतु पत्रधूमसमप्रभ। रौद्ररूप नमस्तुभ्यं मम पीडा निराकुरु। ॐ आदिदेव नमस्तुभ्यं सप्त सप्ते दिवाकरः। आयुरारोग्य मे देहि कुरु शान्ति शुभप्रदम्। रोहिणी सुधामूर्ते सुधारूप सुधासन। सोम सौम्यो भवास्माकं सर्वारिष्टं निवारय। कुजकुप्रभावोऽपि त्वं मङ्गलः परिध्यसे। अमङ्गलं निहत्यासु सर्वदा यक्षमङ्गलम्। बुधत्वं बुद्धिजननो बोधिवान् सर्वदा नृणां। त्वां बबोधं कुरु मे सोमपुत्र नमोऽस्तु ते। वेदशास्त्रार्थतत्त्वज्ञ ज्ञानविज्ञानपारग। विबुधार्तिहरो नित्यं देवाचार्य नमोऽस्तु ते। भार्गवो भर्गजनन शुचिश्रुतिविशारद। हृत्वा ग्रहकृतान् दोषा नारोग्य देहि मे सदा। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं। छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। महाशिरया महावक्रो दीर्घदृष्टो महाबलः। मुण्डकायोर्धकेशी च पीडां हरतु मे तमः। अधः स्तार्धाङ्गभूकेतु पत्रधूमसमप्रभ। रौद्ररूप नमस्तुभ्यं मम पीडा निराकुरु। ॐ आदिदेव नमस्तुभ्यं सप्त सप्ते दिवाकरः। आयुरारोग्य मे देहि कुरु शान्ति शुभप्रदम्। रोहिणी सुधामूर्ते सुधारूप सुधासन। सोम सौम्यो भवास्माकं सर्वारिष्टं निवारय। कुजकुप्रभावोऽपि त्वं मङ्गलः परिध्यसे। अमङ्गलं निहत्यासु सर्वदा यक्षमङ्गलम्। बुधत्वं बुद्धिजननो बोधिवान् सर्वदा नृणां। त्वां बबोधं कुरु मे सोमपुत्र नमोऽस्तु ते। वेदशास्त्रार्थतत्त्वज्ञ ज्ञानविज्ञानपारग। विबुधार्तिहरो नित्यं देवाचार्य नमोऽस्तु ते। भार्गवो भर्गजनन शुचिश्रुतिविशारद। हृत्वा ग्रहकृतान् दोषा नारोग्य देहि मे सदा। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं। छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। महाशिरया महावक्रो दीर्घदृष्टो महाबलः। मुण्डकायोर्धकेशी च पीडां हरतु मे तमः। अधः स्तार्धाङ्गभूकेतु पत्रधूमसमप्रभ। रौद्ररूप नमस्तुभ्यं मम पीडा निराकुरु। ॐ आदिदेव नमस्तुभ्यं सप्त सप्ते दिवाकरः। आयुरारोग्य मे देहि कुरु शान्ति शुभप्रदम्। रोहिणी सुधामूर्ते सुधारूप सुधासन सोम सौम्यो भवास्माकं सर्वारिष्टं निवारय। कुजकुप्रभावोऽपि त्वं मङ्गलः परिध्यसे अमङ्गलं निहत्यासु सर्वदा यक्षमङ्गलम्। बुधत्वं बुद्धिजननो बोधिवान् सर्वदा नृणां त्वां बबोधं कुरु मे सोमपुत्र नमोऽस्तु ते। वेदशास्त्रार्थतत्त्वज्ञ ज्ञानविज्ञानपारग विबुधार्तिहरो नित्यं देवाचार्य नमोऽस्तु ते। भार्गवो भर्गजनन शुचिश्रुतिविशारद हृत्वा ग्रहकृतान् दोषानारोग्य देहि मे सदा। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। महाशिरया महावक्रो दीर्घदृष्टो महाबलः मुण्डकायोर्धकेशी च पीडां हरतु मे तमः। अधः स्तार्धाङ्गभोकेतु पत्रधूमः समप्रभ रौद्ररूप नमस्तुभ्यं मम पीडा निराकुरु। ॐ आदिदेव नमस्तुभ्यं सप्त सप्ते दिवाकरः। आयुरारोग्य मे देहि कुरु शान्ति शुभप्रदम्। रोहिणी सुधामूर्ते सुधारूप सुधासन सोम सौम्यो भवास्माकं सर्वारिष्टं निवारय। कुजकुप्रभावोऽपि त्वं मङ्गलः परिध्यसे अमङ्गलं निहत्यासु सर्वदा यक्षमङ्गलम्। बुधत्वं बुद्धिजननो बोधिवान् सर्वदा नृणां त्वां बबोधं कुरु मे सोमपुत्र नमोऽस्तु ते। वेदशास्त्रार्थतत्त्वज्ञ ज्ञानविज्ञानपारग विबुधार्तिहरो नित्यं देवाचार्य नमोऽस्तु ते। भार्गवो भर्गजनन शुचिश्रुतिविशारद हृत्वा ग्रहकृतान् दोषानारोग्य देहि मे सदा। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। महाशिरया महावक्रो दीर्घदृष्टो महाबलः मुण्डकायोर्धकेशी च पीडां हरतु मे तमः। अधः स्तार्धाङ्गभोकेतु पत्रधूमः समप्रभ रौद्ररूप नमस्तुभ्यं मम पीडा निराकुरु। ॐ आदिदेव नमस्तुभ्यं सप्त सप्ते दिवाकरः। आयुरारोग्य मे देहि कुरु शान्ति शुभप्रदम्। रोहिणी सुधामूर्ते सुधारूप सुधासन सोम सौम्यो भवास्माकं सर्वारिष्टं निवारय। कुजकुप्रभावोऽपि त्वं मङ्गलः परिध्यसे। अमङ्गलं निहत्यासु सर्वदा यक्षमङ्गलम्। बुधत्वं बुद्धिजननो बोधिवान् सर्वदा नृणां। त्वां बबोधं कुरु मे सोमपुत्र नमोऽस्तु ते। वेदशास्त्रार्थतत्त्वज्ञ ज्ञानविज्ञानपारग विबुधार्तिहरो नित्यं देवाचार्य नमोऽस्तु ते। भार्गवो भर्गजनन शुचिश्रुतिविशारद हृत्वा ग्रहकृतान् दोषानारोग्य देहि मे सदा। ओणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। महाशिरया महावक्रो दीर्घदृष्टो महाबलः। मुण्डकायोर्धकेशी च पीडां हरतु मे तमः। अधस्तार्धाङ्गभूकेतु पत्रधूमः समप्रभ। रौद्ररूप नमस्तुभ्यं मम पीडा निराकुरु।